ओम मुनित्रयं नमस्कृत्य तृप्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तद् एकवारं स्मरामः। गतपाठे वयम् एकशेषप्रकरणे स्मः। एकशेषप्रकरणे अपि तृतीयः पाठः अस्माकं प्रवृत्तः गतः पाठः। तस्मिन् तृतीयपाठे अस्माभिः सूत्रं पठितं पुमान् स्त्रिया इति। तत्र पुमान् स्त्रिया इत्यत्र उदाहरणं पठितं हंसी च हंसश्च हंसौ इति। स्त्रिया सहोक्तौ पुमान् शिष्यते तल्लक्षणः एव विशेषः चेत् इति सूत्रार्थः च पठितः। ततः परं सूत्रं पठितं भ्रातृपुत्रौ स्वसृदुहितृभ्याम् इति। तत्र स्वसृदुहितृभ्यां सह उक्तौ क्रमात् भ्रातृपुत्रौ शिष्येते इति सूत्रार्थः दृष्टः व्याख्यायां। ततश्च भ्राता च स्वसा च भ्रातरौ पुत्रश्च दुहिता च पुत्रौ इति प्रयोगः तत्र दृष्टः, उदाहरणद्वयं दृष्टं। ततः अस्माभिः सूत्रं पठितं नपुंसकमनपुंसकेनैकवच्चास्यान्यतरस्याम् इति। तत्र अक्लीबेन सहोक्तौ क्लीबं शिष्यते तच्च वा एकवत् स्यात् तल्लक्षणः एव विशेषश्चेत् इति सूत्रार्थः दृष्टः। शुक्लः पटः शुक्लाशाटी शुक्लं वस्त्रं तदिदं शुक्लं तानीमानि शुक्लानि इति विकल्पेन तत्र एकवद्भावव्यवस्था अपि दृष्टा। समीचीनम् इति एतावान् विषयः गतसूत्रे अस्माभिः पठितः। इदानीं तावत् वयम् अग्रे पठामः। अग्रे अस्माकं तत्पुरुष एकशेषप्रकरणे अत्र अयं चतुर्थः पाठः प्रवर्तते। चतुर्थे अस्मिन् पाठे अग्रिमं सूत्रम् अस्ति अस्माकं पिता मात्रा इति। तत्र पिता इति शब्दः प्रथमाविभक्तेः एकवचनान्तः वर्तते। मात्रा इति शब्दः मातृ इति शब्दस्य तृतीयाविभक्तेः एकवचनान्तं पदं वर्तते मात्रा इति। पिता तु इति प्रथमान्तं। नपुंसकमनुपुंसकेनैकवच्चास्यान्यतरस्याम् इत्यस्मात् सूत्रात् अन्यतरस्याम् इत्यनुवर्तते। सरूपाणाम् एकशेष एकविभक्तौ इत्यस्मात् सूत्रात् तत्र शेषः इत्यनुवर्तते। अतः सूत्रार्थः कथम् उच्यमानः वर्तते तत् पश्यामः। किं कथयति मूले पश्यन्तु। मात्रा सहोक्तौ पिता वा शिष्यते इति। एवं खलु? नाम यत्र द्वन्द्वे मातृशब्दः पितृशब्दश्च पठितः भवति तत्र मातृशब्दः पितृशब्दः अवशिष्यते। पितृशब्दस्य शेषः भवति परन्तु विकल्पेन भवति इति। पश्यन्तु, व्याख्याता कथयति पुमान् स्त्रिया इत्यत्र सरूपाणाम् इत्यनुवृत्तेः अप्राप्तौ इदं वचनं विकल्पार्थं च।
पुमांस्त्रिया इत्यत्र सरूपाणाम् इति अनुवर्तते, नाम सरूपाणामेव एकशेषः तत्र। अतः उदाहरणम् अस्माभिः दृष्टमासीत्, हंसश्च हंसी च, तत्र तल्लक्षणश्चेदेव विशेषः इत्यस्य अनुवर्तनं भवति स्म। अतः पुंस्त्वस्त्रीत्वमातृकृतवैरूप्यात् तत्र पुल्लिङ्गः हंसशब्दः शिष्यते स्म। अन्या तु प्रकृतिः तत्र समाना वर्तते। हंसशब्दः पुल्लिङ्गे भवति, हंसशब्दादेव स्त्रीलिङ्गे तत्र स्त्रीप्रत्ययवाचकः स्त्रीप्रत्ययः तत्र भवति, ङीप् ङीष् कश्चन। हंसस्य पत्नी चेत् ङीष् इति भवति। अस्तु, तर्हि तत्र तु सरूपाणाम् इति अनुवर्तते। अतः तेन अत्र एकशेषः वक्तुं न शक्यते। केन? पुमान् स्त्रिया इत्यनेन। कुतः? यतः अत्र रूपभेदः वर्तते। पितृशब्दस्य यत्स्वरूपं तत्स्वरूपं मातृशब्दस्य नास्ति। अतः तद् कथयन् अस्ति व्याख्या। पुमान् स्त्रिया इत्यत्र सरूपाणाम् इत्यनुवृत्तेः अप्राप्तौ, सरूपाणामेव एकशेषः, अतः तेन अत्र प्राप्तिः न जायते, तस्य प्राप्तिरेव अत्र नास्ति। प्राप्तौ इदं वचनं विकल्पार्थञ्च, अपि च एतेन विकल्पः अपि क्रियते। अन्यतरस्याम् इत्यस्य अनुवृत्तिद्वारा विकल्पः अपि अत्र अस्माभिः साध्यते। अतः विकल्पोऽपि अस्ति, अतः अस्य सूत्रस्य आरम्भः इत्यर्थः। अग्रे कथयति, मातापितरौ इति उदाहरति। तत्र विकल्पेन खलु एकशेषः। ततः अपि पूर्वं मूले पश्यन्तु, मूले तु माता च पिता च पितरौ, मातापितरौ इति, पितरौ इति साधितं मातु, माता च पिता च इति लौकिकविग्रहः, मातृ सु पितृ सु इति अलौकिकविग्रहः, चार्थे द्वन्द्वः इत्यनेन समासः, प्रातिपदिकसंज्ञा सुब्लुक्, मातृपितृ इति आयाति इति लभ्यते। मातृपितृ इत्यतः द्विवचनस्थः प्रत्ययः भवति मातृपितरौ। नैव, एकशेषः अपि भवति खलु। पुमान् स्त्रिया पितामात्रा इत्यनेन एकशेषः भवति, पितृशब्दः अवशिष्यते, पितृशब्दात् द्विवचनः द्विवचनस्थः प्रत्ययः, पितृ औ पितरौ इति भवति। पितृ इत्यत्र ऋवर्णस्य गुणः, पितरौ इति सिद्ध्यति। अयं पितृशब्दस्य एकशेषः विकल्पेन खलु। अतः पक्षे तत्र माता शब्दः तथैव तिष्ठति, मातृशब्दः न लुप्यते। यत्र एकशेषः न भवति तत्र मातृपितृ इत्येव तत्र प्रयोगः स्वीक्रियते। अतः मातृपितृशब्दादेव तत्र विभक्तिः भवति। अतः मातापितरौ इत्युच्यते। अतः पितरौ मातापितरौ इति रूपद्वयं भवति, नाम विकल्पेन एकशेषः इत्यर्थः। मातृपितृ इत्यवस्थायां मातृ इत्यत्र यः ऋवर्णः अस्ति तस्य ऋवर्णस्य आनङादेशः भवति। स च अस्माभिः पठितः अस्ति पूर्वम्। आनङृतो द्वन्द्वे इति द्वन्द्वसमासे तद्वयं पठित्वा आगताः स्मः। समीचीनम्। अग्रे कथयति व्याख्याता मातापितरौ इत्यत्र कथयति। किं कथयति? पितुः दशगुणं माता गौरवेणातिरिच्यते इति अस्ति। मातुः दशगुणीभूतं गौरवं भवति। दश गुणाधिक्यस्य गौरवं भवति मातुः कस्य अपेक्षया? पितुः अपेक्षया। माता गौरवेण अतिरिच्यते, नाम तस्याः गौरवम् अधिकं वर्तते इति स्मृत्या मातुः अभ्यर्हितत्वात् पूर्वनिपातः। केन? अभ्यर्हितञ्च इत्यनेन वार्तिकेन। अतः
मातृशब्दस्य पूर्वनिपातः भवति। यथा माता पितरौ यस्मिन् पक्षे शेषः न भवति तत्र माता पितरौ इत्येव भवति। यत्र तु शेषः भवति तत्र तु पितरौ, यत्र पितृशब्दस्य शेषः भवति तत्र तु पितरौ इत्येव उदाहरणम्। अग्रे कथयति आनं घृतः इत्यानं तदस्माभिः विचारितमेव। एतावान् एव विशेषः एतत् सूत्रगतः वर्तते। समीचीनम्। अग्रे सूत्रम् अस्ति, पठति किं? श्वशुरश्वश्र्वा इति। तस्य पदपरिचयं पश्यामः। श्वशुरः इति प्रथमाविभक्तेः एकवचनं, श्वश्र्वा इति तृतीयाविभक्तेः एकवचनं भवति। तत्र अन्यतरस्याम् इत्यस्य अनुवर्तनं भवति। नपुंसकमनुपुंसकेन एकवचनास्यान्यतरस्याम् इत्यस्मात् सरूपाणाम् एकशेष विभक्तौ इत्यतः शेषः इति अनुवर्तते। समीचीनम्। इदानीं सूत्रार्थं प्रति अस्माभिः गन्तव्यं वर्तते। मूले सूत्रार्थः इत्थम् उच्यमानः वर्तते, पश्यन्तु। श्वश्र्वा सः उक्तौ श्वशुरः वा शिष्यते तल्लक्षणः एव विशेषश्चेत् इति इत्युच्यते। श्वश्रूः श्वशुरः अनयोः शब्दयोः सामान्यः परिचयः अस्माकं स्यादेव, नापि अस्ति तर्हि अपि कर्तव्यः। पत्न्याः जननी श्वश्रूः इत्युच्यते। पत्न्याः जनकः अर्थात् पिता श्वशुरः इत्युच्यते। अथवा पत्युः जननी अपि श्वश्रूः भवति। पत्युः पिता अपि श्वशुरः भवति। समीचीनम्। अस्तु, तर्हि सूत्रार्थः दृष्टः। तत्र कथयति अग्रे व्याख्याता, श्वश्राः अपि मातृतुल्यत्वोक्तेः श्वश्राः अपि मातृतुल्यत्वोक्तेः अभ्यर्हितत्वं श्वश्र्वाः अभ्यर्हितत्वं वर्तते। कुतः? उक्तत्वं तस्याः वर्तते, न मातृतुल्या सा भवति इति कृत्वा। अतः तस्याः पूर्वनिपातः भवति इति केन? अभ्यर्हितञ्च इति तदर्थम् इदमुच्यमानं वर्तते। समीचीनं। कथयति अग्रे, श्वश्रूः पूर्वजपत्नी च मातृतुल्या प्रकीर्तिता इति स्मृतेः। स्मृतौ तथा उच्यते। कथयति, इह तल्लक्षणग्रहणानुवृत्तिः स्पष्टार्था। तल्लक्षणग्रहणानुवृत्तिः अत्र स्पष्टतार्थम् उक्तं वर्तते। कुतः? श्वशुरः श्वश्र्वा इति शब्दग्रहणात्। शब्दग्रहणसामर्थ्यादेव वस्तुतः तस्याः अनुवृत्तेः अत्र अपेक्षा नास्ति। साक्षात् एव शब्दयोः ग्रहणं कृतं वर्तते खलु। पुमान् स्त्रिया इत्यत्र अङ्गीकुर्मः, तत्र शब्दाः न परिगणिताः। अतः तत्र तु तल्लक्षणश्चेदेव विशेषः इत्यस्य अनुवर्तनं शक्यते। परन्तु प्रकृते तु साक्षात् शब्दः एव पठितः। कयोः शब्दयोः मध्ये कस्य अवशेषः कस्य शेषः कर्तव्यः इति साक्षादेव उच्यमानं वर्तते। अतः तल्लक्षणश्चेदेव विशेषः इति नापि उच्यते चेदपि नास्ति तत्र कापि हानिः। अतः स्पष्टतार्थमेव स्वीकृता अत्र तस्य अनुवृत्तिः इति कथयति। इति तर्हि रूपसिद्धिः तु कर्तव्या खलु। रूपद्वयम् अस्माभिः निर्मातव्यं। श्वशुरौ श्वश्रूश्वशुरौ इति च। एकं रूपं किं? श्वशुरौ। अपरञ्च रूपं किं? श्वश्रूश्वशुरौ इति। तर्हि लौकिकविग्रहः कथं? मूले दत्तः श्वश्रूश्च श्वशुरश्च।
अलौकिकविग्रहः कथं? श्वश्रू सु श्वशुर सु, एवं किल? तत्र चार्थे द्वन्द्वः समासः प्रातिपदिकसंज्ञा सुब्लुक् श्वश्रू श्वशुर, श्वश्रू इत्यस्य अभ्यर्हितत्वात् पूर्वनिपातः। श्वश्रू श्वशुर इत्यवस्थायां तत्र श्वश्रू इत्यस्य लोपः भवति, श्वशुरशब्दः एव अवशिष्यते। तस्मात् द्विवचनस्थः प्रत्ययः श्वशुरौ इति प्रयोगः भवति। विकल्पेन एषः एकशेषः, विकल्पेन एषः शेषः इति कृत्वा श्वश्रू श्वशुरौ इति उदाहरणान्तरमपि अत्र भवति। अतः एवम् उदाहरणे अपि अस्माभिः वैचित्र्यं वैशिष्ट्यं च अत्र लक्षितम्। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे। अग्रिमं सूत्रम् इदानीं वयं प्रविशामः। अग्रिमं सूत्रं वर्तते त्यदादीनि सर्वैर्नित्यम् इति। तत्र पदच्छेदः द्रष्टव्यः। त्यदादीनि इति प्रथमाविभक्तेः बहुवचनान्तं भवति पदं। सर्वैः इति तृतीयाविभक्तेः बहुवचनान्तं वर्तते सर्व इति शब्दस्य। नित्यं, नित्यमिति प्रथमान्तं वर्तते, प्रथमाविभक्तेः एकवचनान्तं वर्तते। समीचीनं। तत्र अनुवर्तनं कस्य कस्य इति द्रष्टव्यमस्ति। अत्र सरूपाणाम् एकशेष एकविभक्तौ इत्यतः शेषः इति अनुवर्तते, तावदेव। भवतु, सूत्रार्थः द्रष्टव्यः अस्ति। सर्वैरिति व्याख्याता किमपि कथयति। सर्वैरिति त्यदादिभिः इतरैश्च इत्यर्थः। सूत्रार्थं मूले पश्यन्तु। सर्वैः सहोक्तौ त्यदादीनि नित्यं शिष्यन्ते, नित्यतया तेषां शेषः भवति। सर्वैः सह, सर्वशब्देन तत्र सर्वेपि गृहीताः, ये केऽपि तत्र यानि कानि अपि तत्र पदानि वर्तन्ते, यैः कैः सह अपि यदि त्यदादीनि पठ्यन्ते तर्हि तेषां नित्यतया शेषः भवति। नित्यार्थः कुतः? तत्र सूत्रे नित्यम् इत्युक्तम् इत्यतः। समीचीनम्। अतः तत्र सूत्रार्थः अस्माभिः दृष्टः। व्याख्याता किं कथयन् अस्ति? उदाहरणसम्बद्धां चर्चां कुर्वन् अस्ति। उदाहरणादपि पूर्वम् एकः विषयः अत्र इतो ज्ञातव्यः। त्यदादीनि, अस्य विग्रहः त्यद आदि येषां ते येषां तानि त्यदादीनि इति बहुव्रीहिसमासः तत्र अस्ति। इति कुतः मया उक्तम् इति चेत्, यद्यपि पूर्वं स्पष्टः एव अयं विषयः, तत् त्यदादिगणः स्मर्तव्यः। यद्यपि वयं जानीमः त्यदादिगणविषयकः विचारः विस्तरेण अस्माभिः पूर्वं कृतः वर्तते। तत्र सर्वादिगणे अवान्तरगणः भवति त्यदादिगणः। तत्र शब्दाधिकारे अस्माभिः त्यदादिनामः इत्यादि सूत्रपठनसमये इदं पठितमासीत्। तत्र तद्, यद्, एतद्, इदम्, अदस्, एक, द्वि, युष्मद्, अस्मद् भवतु किम् इति तद् शब्दानन्तरम् एते शब्दाः भवन्ति। परन्तु तत्र एकं वार्तिकमपि पठितमासीत्। किं? द्विपर्यन्तानामेवेष्टिः, नाम द्विपर्यन्ताः एव त्यदादयः गृह्यन्ते इति। अतः तद्, यद्, तद्, इदम्, अदस्, एक, द्वि एतावत् पर्यन्तमेव त्यदादयः भवन्ति। ततः अग्रे युष्मद्, अस्मद् भवतु किम् इति एते त्यदादयः न भवन्ति। परन्तु द्विपर्यन्तानामेवेष्टिः इति यद् वार्तिकमस्माभिः शब्दाधिकारे पठितं, तस्य
कृते अन्तर्भावः नास्ति। क्व त्यदादीनि सर्वैर्नित्यम् इति सूत्रसन्दर्भे सः नियमः न प्रवर्तते। कुतः न प्रवर्तते इति मूले इति व्याख्यात्रा वक्ष्यते। तद् वयं तस्य विचारस्य स्पष्टताम् अत्रैव करिष्यामः। भवतु नाम। एवं तर्हि तत्र उदाहरणम् इदानीम् अग्रे चर्चनीयं वर्तते। किं कथयति? तौ इति कथयति। उदाहरणं दत्तं खलु मूले। किं पश्यन्तु, सः च देवदत्तश्च तौ कथयति। अत्र देवदत्तशब्दः निवर्तते, तच्छब्दस्तु शिष्यते। तद्देवदत्तौ इति न भवति। अस्तु, किं कथयति? न, अलौकिकविग्रहः कः वर्तते? सः च देवदत्तश्च, एवं खलु। अलौकिकविग्रहः कथं? तदसु देवदत्तसु। चार्थे द्वन्द्वः इत्यनेन समासः प्रातिपदिकसंज्ञा सुब्लुक्। किमायातं? तद् देवदत्त इत्यवस्थायां त्यदादीनि सर्वैर्नित्यम् इत्यनेन त्यदादिगणे पठितः यः तद् इति शब्दः सः एव शिष्यते। देवदत्तः इति लुप्यते, सः निवर्तते, सः न तिष्ठति। अतः तद् इति शब्दात् द्विवचनस्थः प्रत्ययः औ इति भवति, तौ इति प्रयोगः भवति। यः शिष्यते सः लुप्यमानार्थाभिधायी। अतः प्रकृते तद् शब्देन तस्यापि देवदत्तस्यापि अर्थबोधः भवति। समीचीनं। तदेव उक्तवान् अग्रे, तच्छब्दस्तु शिष्यते। देवदत्तः निवर्तते, तच्छब्दस्तु शिष्यते। कथयति? तद्देवदत्तौ इति न भवति। सः च देवदत्तश्च तद्देवदत्तौ इति न प्रयोक्तव्यं। सः प्रयोगः असाधुप्रयोगः, तौ इत्येव प्रयोक्तव्यम्। अथवा वाक्यत्वेन प्रयोगः कर्तव्यः, सः च देवदत्तः च। परन्तु नित्यतया शिष्यते इत्युक्तं खलु, नित्यं शिष्यन्ते इत्युक्तम्। अतः न, परन्तु यत्र द्वन्द्वस्य खलु अयम् अपवादः। यत्र द्वन्द्वमेव न क्रियते, वाक्यमेव क्रियते, तर्हि तत्र तु वाक्यमपि सम्भवेत् खलु। सः च देवदत्तश्च इति द्वन्द्वात् परं तु तत्र एकः एव, एकस्य एव शेषः तत्र मन्तव्यः, तौ इत्येव कर्तव्यम् इति अभिप्रायः। व्याख्याता कथयति, व्याख्याता प्रत्युदाहरति। किं? सर्वैः किं नाम मूले तत्र सूत्रे सर्वैः इति कुतः उच्यते? त्यदादीनि नित्यम् इत्येव उच्यतां। सर्वैः इति कुतः उच्यते इति चेत् तस्य समाधानं कथयति। प्रत्यासत्या त्यदादिभिः एव सः उक्तौ इत्यर्थः मा भूत् इत्येतदर्थं। प्रत्यासत्या नाम सामीप्येन। तत्र सर्वैः इति न उच्यते। यदि त्यदादीनि नित्यम् इति यदि उच्यते, तर्हि त्यदादयः ये सन्ति तेषामेव मिथः तत्र शेषः न स्यात्। परन्तु त्यदादीनि इमानि यदा तद्भिन्नैः अन्यैः सह, तैः सह अपि, परन्तु अन्यैः सह, सर्वशब्देन त्यदादयः अपि गृहीताः, अपि च अन्ये अपि गृहीताः, एवं खलु। अत एव उपरि तत्र पश्यन्तु, त्यदादिः सर्वैः इति एतदनन्तरं व्याख्यात्रा किम् उक्तं? त्यदादिभिः इतरैश्च इति, एवं खलु। नाम त्यदादीनि यानि शब्दस्वरूपाणि सन्ति तानि त्यदादिभिः इतरैश्च शिष्यन्ते इति। परन्तु यदा प्रकृते तु अस्माभिः त्यदादिगणे पठितानां तत्र त्यदादिभिन्नेन सह उक्तौ उदाहरणं दृष्टमस्ति। किं? सः च देवदत्तश्च। तत्र सः इति सर्वनामसंज्ञकः त्यदादिगणपठितः शब्दः, अपि च देवदत्तः इति तु त्यदादिगणपठितः शब्दः न, एवं खलु। अतः तत्र यदि सर्वैः इति न पठ्येत तर्हि तु
त्यदादयः ये सन्ति ते त्यदादयः त्यदादिभिः सह एव यदा उच्यन्ते तर्हि त्यदादीनाम् एव तत्र एकशेषः, तर्हि त्यदादीनाम् एकशेषः स्यात्, त्यदादीनां शेषः स्यात् इति अर्थः स्यात्। यदि सर्वैः इति न पठ्येत, कथं प्रत्यासत्या, नाम त्यदादिगणे पठितानां शब्दानां मिथः तत्र सामीप्यवशात् अथवा त्यदादीनामेव सः प्रसङ्गः तर्हि स्यात् इति। तर्हि त्यदादिषु अपि तत्र कस्य अन्तर्भावः स्यात्, कस्य शेषः स्यात् इत्यपि तत्र समस्यायाः उत्पत्तिः स्यात्। यद्यपि तामपि व्यवस्थां वयम् अचिरेण अधुनैव पठिष्यामः, अत्रैव पठिष्यामः। नाम त्यदादीनां मिथः यदा तत्र उक्तिः भवति, मिथः पाठः अथवा समासः भवति द्वन्द्वः, तर्हि तयोः कस्य शेषः स्यात् इति अचिरेण अधुनैव पठिष्यते अग्रे। परन्तु प्रकृते यदि सर्वैः इति ग्रहणं न स्यात् तर्हि त्यदादिभिः सह एव उक्तौ तत्र तेषु एव कस्यचित् शेषः भवेत् खलु। त्यदादिभिन्नप्रसङ्गे शेषः न स्यात्, त्यदादिभिन्नशब्दयोगे सति शेषः न स्यात्, यथा सः च देवदत्तश्च। अतः त्यदादिभिः सह उक्तौ त्यदादयः अवशिष्येरन् इति तु अर्थः अस्ति एव, परन्तु त्यदादिभिन्नैः सह अपि देवदत्तादिभिः सह अपि उक्तौ सत्यां तत्र त्यदादीनाम् एकशेषः, त्यदादीनां शेषः स्यात् इत्येतदर्थं तत्र सूत्रे सर्वैः इति पदस्य ग्रहणं कृतं वर्तते इत्यर्थः। समीचीनम् इति प्रयोजनं सर्वैः इति पदस्य कथयति। इदानीम् अग्रे किं कथयति चेत् तद्द्रष्टव्यम्। वार्तिकम् अस्ति अग्रे। त्यदादीनां मिथ इति मूले पश्यन्तु। त्यदादीनां मिथः सहोक्तौ यत्परं तच्छिष्यते। एतावता तु अस्माभिः त्यदादिगणपठितस्य शब्दस्य त्यदादिभिन्नशब्देन सह शेषव्यवस्था दृष्टा। सः च देवदत्तश्च तौ। इदानीं यत्र मिथः त्यदादयः एव भवन्ति तत्र कस्य शेषः स्यात् इत्युच्यते। तद्विषये तद्नियमविषये इदं वार्तिकस्य पदच्छेदं पश्यन्तु। त्यदादीनां षष्ठीविभक्तेः बहुवचनम् अस्ति। मिथः इति अव्ययं भवति, सः इत्यपि अव्ययं वर्तते। उक्तौ इति सप्तमी विभक्तेः एकवचनम् अस्ति उक्ति इति शब्दस्य। यत्परं, यत् इति नपुंसकलिङ्गे प्रथमान्तं, परम् इत्यपि नपुंसकलिङ्गे प्रथमान्तं। तत् इत्यपि तच्छब्दस्य नपुंसकलिङ्गे प्रथमान्तं। शिष्यते इति क्रियापदं वर्तते लटि। नाम त्यदादिगणे पठितानां शब्दानां कश्चन क्रमः अस्ति। तद्, यद्, एतद्, इदम्, अदस्, एक, द्वि। तत्र त्यदशब्दानन्तरं यद् आगच्छति, ततः परं एतद् आगच्छति, ततः परम् इदम् आगच्छति, ततः परम् अदस् आगच्छति, ततः परम् एक, ततः परं द्वि। एवं खलु। अतः तत्र वयं निर्णेतुं शक्नुमः कः शब्दः पूर्वः कश्च परः, अथवा किं शब्दस्वरूपं पूर्वं, किं शब्दस्वरूपं परं। तद् शब्दः पूर्वं चेत् यद् शब्दः परं वर्तते, यद् शब्दः पूर्वं चेत् एतद् शब्दः परं वर्तते। नाम कः शब्दः कस्मात् अनन्तरं वर्तते इति वयं गणपाठं दृष्ट्वा ज्ञातुं शक्नुमः। अतः कथयति तेषां त्यदादीनां मिथः यदा उक्तिः भवति, अथवा मिथः ते द्वन्द्वादिषु यदा पठ्यन्ते तदा यत् परं भवति, नाम त्यदादिगणे यस्य क्रमः परः वर्तते सः अवशिष्यते, तस्य शेषः भवति इति। समीचीनं। कथयति भाष्ये स्थितमेतत्, इदं भाष्ये स्थितम् अस्ति इत्यर्थः।
तत्र अग्रे कथयति यत् परमिति कथयति त्यदादिगणे यत् परं पठितं तत् शिष्यते इत्यर्थः। उदाहरणे इतोपि आधिक्येन स्पष्टता भविष्यति, परन्तु एतावान् विषयः तु तत्र ज्ञातव्यः। सामान्येन वार्तिकस्य अर्थस्तु स्पष्टीकर्तव्यः एव। कथयति कुतः परस्य एव अवशेषः, वार्तिकबलादेव वा अथवा शास्त्रीयापि तत्र काचित् युक्तिः। यद्यपि वार्तिकं स्वयमेव शास्त्रं वर्तते, परन्तु तत्र शास्त्रीयामपि प्रसिद्धां युक्तिं समारयति। अग्रे कथयति किं शब्दपरविप्रतिषेधाश्रयणादिति भावः। विप्रतिषेधे परं कार्यम्। अतः अत्रापि एतेषु शब्देषु अपि तत्र कस्य अवशेषः भवतु इति चेत् परस्य एव अवशेषः, परस्य एव शेषः तत्र भवतु। परशब्दस्य विप्रतिषेधाश्रयणात्, नाम परशब्दः प्रकृते विप्रतिषेधार्थे प्रयुक्तः। क्व यत् परं तच्छिष्यते। न तथा न, किं शब्दपरविप्रतिषेधात्, विप्रतिषेधाश्रयणात् नाम शब्दपरकं विप्रतिषेधम् आश्रित्य अत्र। नाम तत्र त्यदादीनां यदा मिथः तत्र उक्तिः जायमाना वर्तते, तदा त्यदादीनि अवशिष्यन्ते इति उक्तं। केन सूत्रेण? त्यदादिः सर्वैर्नित्यं। सर्वशब्देन त्यदादीनामपि ग्रहणं भवत्येव। अतः त्यदादीनि अवशिष्यन्ते। तर्हि उभयोः कयोश्चित् द्वयोः त्यदादिनोः उक्तौ तत्र पूर्वस्यापि उक्तिः प्राप्ता, पूर्वस्यापि शेषः प्राप्तः, अपरस्यापि शेषः प्राप्तः। केन? सूत्रेण त्यदादीनि सर्वैर्नित्यम्। तर्हि एकः वदति मम शेषः भवतु, अपरः वदति मम शेषः भवतु। त्यदादीनि सर्वैर्नित्यम् इति सूत्रम् अस्ति। अतः तत्र तादृश अव्यवस्थायां तत्र तादृशविप्रतिषेधे परस्य एव बलीयस्त्वं भवति। नाम त्यदादिगणे यः परः वर्तते तस्य एव शेषः भवति इति अर्थः। उदाह्रियते। मूले पश्यन्तु। सः च यश्च यौ, सः च यश्च यौ इत्येव भवति। सः च यश्च तौ इति न भवति। सः च यश्च इत्यनयोः उभयोः द्वन्द्वः यदि क्रियते, अलौकिकविग्रहः कथं? सः च यश्च। लौकिकविग्रहः न, लौकिकविग्रहः पुस्तके अस्ति। सः च यश्च। अलौकिकविग्रहः कथं? तद्सु यद्सु। समासः प्रातिपदिकसंज्ञा सुब्लुक्। तद् यद् इति लभ्यते। तद् यद् इति वयं यदि पश्यामः, तत्र इत्यनयोः उभयोः अपि स्थितिं त्यदादिगणे पश्यामः चेत्, तर्हि तद् शब्दापेक्षया परः भवति यद् इति शब्दः। अतः सः यद् इति शब्दः एव शेषः, तस्य एव शेषः भवति। अतः यौ इति भवति। प्रथमाविभक्तेः द्विवचने यौ इति प्रयोगः भवति। अग्रे स्त्रीलिङ्गे उदाहरति। सा च या च ये। अत्रापि तथैव। सा इत्यत्र तद् इति शब्दः वर्तते, मूलशब्दः। या इत्यत्र यद् इति मूलशब्दः वर्तते। अतः तत्र सा च या च इत्यनयोः तत्र त्यदादिगणे गणे यः परः शब्दः वर्तते, यद् तस्य एव एकशेषः भवति। अतः द्विवचने ये इति प्रयोगः भवति इत्यर्थः। समीचीनम्। अग्रे कथयति। त्यदादिगणे यच्छब्दस्य तच्छब्दात् ऊर्ध्वं पाठात् परत्वात् सः एव शिष्यते इति भावः। पङ्क्तेः अभिप्रायः अस्माभिः पूर्वं व्याख्यातः। समीचीनम्। अग्रे मूले कथयति किं? पूर्वशेषोऽपि इति पश्यन्तु। मूलं पूर्वशेषोऽपि दृश्यते इति भाष्यं। नाम भोः क्वचित् पूर्वशेषः अपि दृश्यते, परशेषः एव न। क्वचित् प्रयोगे, शिष्टानां प्रयोगे पूर्वशेषः अपि दृश्यते।
इति भाष्यं कथयति अग्रे, तस्य व्याख्यानं करोति। परशब्दस्य इष्टवाचित्वात् क्वचित् पूर्वमपि शिष्यते इति भावः। विप्रतिषेधे परं कार्यम् इत्युच्यते। परशब्दः इष्टवाचकः, अतः वार्तिके अपि सहोक्तौ किमुक्तं, त्यदादीनां मिथः सहोक्तौ यत्परं तत् अवशिष्यते। परं नाम तस्य कः अर्थः? अभीष्टं यद् वर्तते, अभीष्टं च कथं ज्ञातव्यं? प्रयोगं दृष्ट्वा। प्रयोगोऽपि यस्य कस्य न, प्रयोगः केवलः तत्र शिष्टचेष्टितः एव, शिष्टेन व्यवहृतः प्रयोगः एव तत्र गृह्यते। अतः परशब्दस्य अभीष्टवाचकत्वमपि भवति इति विप्रतिषेधे परं कार्यम् इत्यत्र उच्यते। अस्तु, कथयति अत्र। तर्हि अयमपि प्रयोगः सिद्ध्यति। उपरि पश्यन्तु, सः च यश्च तौ इत्यपि भवति इत्यर्थः, भाष्यप्रामाण्यात् इत्यर्थः। अग्रे व्याख्याता कथयति, अत्र द्विपर्यन्तानामेव इति न भवति। द्विपर्यन्तानामेवेष्टिः इति तु न भवति। नाम पर्यन्तमेव तेदादिगणः वर्तते इति नास्ति। द्विपर्यन्तः एव तेदादिगणः वर्तते इति नास्ति। कुतः? तत्र कारणं दर्शयति अग्रे। किम्? अहञ्च भवांश्चावाम् इति भाष्योक्तेः। भाष्ये अहं च भवांश्च आवाम् इति एकशेषः अहं शब्दस्य कृतः वर्तते। एवं खलु? अहम् इत्यत्र अस्मदिति शब्दः वर्तते, भवान् इत्यत्र भवतु इति शब्दः वर्तते। एतत् शब्दद्वयमपि द्वि इति शब्दात् परे एव पठितं वर्तते। अतः त्यदादिगणः द्विशब्दपर्यन्तः एव भवति इति यदुच्यते द्विपर्यन्तानामेवेष्टिः इत्यनेन, तद् अत्र न प्रवर्तते। नाम अत्र नाम क्व? त्यदादीनि सर्वैर्नित्यम् इत्यत्र न प्रवर्तते। न च त्यदादीनां मिथः सहोक्तौ यत्परं तच्छिष्यते इत्यत्रापि तस्य प्रवृत्तिः नास्ति। अतः भाष्ये तथा प्रयोगवशात् इदं तत्र मन्तव्यं यद्विपर्यन्तानामेवेष्टिः इति अत्र न प्रवर्तते इति। समीचीनम्। इति एतद्गतवार्तिकविशेषः बुद्धौ स्थापनीयः। समीचीनम्। अग्रे इदानीं वार्तिकान्तरं वर्तते। तत्र वार्तिकम् एवं वर्तते। त्यदादितशेषे पुन्नपुंसकतो लिङ्गवचनानि इति। वार्तिकस्य पदच्छेदं पश्यामः। अवधानेन वार्तिकम् अवगन्तव्यं, यतः एतद्वार्तिकमादाय अग्रे किञ्चित् कश्चन विशिष्टः विचारः वर्तते, सः अस्माभिः चर्चनीयः अस्ति। त्यदादितः तसि प्रत्ययान्तम् अव्ययमिदं शेषे षष्ठीविभक्तेः सप्तमीविभक्तेः एकवचनं भवति। अग्रे पुन्नपुंसकतः इत्यपि तसि प्रत्ययान्तम् अव्ययं भवति। ततः लिङ्गवचनानि, लिङ्गानां वचनानि लिङ्गवचनानि इति प्रथमाविभक्तेः बहुवचनान्तः प्रयोगः अयं भवति। समीचीनम्। कथयति वार्तिकस्य अर्थः कथनीयः वर्तते। ततः पूर्वं वार्तिकगतपदस्य अर्थं पदगतव्युत्पत्तिं विस्फोरयति। कः? व्याख्यातः। किं कथयति? आद्यादित्वात् षष्ठ्यर्थे तसिः। क्व? त्यदादितः इत्यत्र, अपि च पुन्नपुंसकतः इत्यत्र उभयत्रापि तसीति प्रत्ययः वर्तते खलु। तर्हि तसेः कः अर्थः?
आद्यादित्वात् नाम आद्यादिगणे तत्र पठितेभ्यः शब्देभ्यः तसि इति प्रत्ययः भवति। सार्वविभक्तिकः तसिः इति प्रत्ययः भवति। आद्यादिभ्य उपसङ्ख्यानम् इति वार्तिकं किञ्चन पठिष्यते अस्माभिः अग्रे तद्धितेषु। अतः आद्यादित्वात् षष्ठ्यर्थे तसि नाम अत्र तसि प्रत्ययः यः विहितः वर्तते सः षष्ठ्यर्थे विधीयते। वदामः खलु कदाचित् वयं बहुशः प्रयोगं कुर्मः खलु, नाम तस्यां विभक्तौ परतः इति। तर्हि परतः तत्र तसिल् प्रत्ययः नावगन्तव्यः पञ्चम्यर्थः, परन्तु तत्र तसि इति प्रत्ययः वर्तते। सः तसि प्रत्ययः सार्वविभक्तिकः भवति। सार्वविभक्तिकः इत्यस्य को अर्थः नाम सर्वेषु अर्थेषु सर्वासु विभक्तिषु सः तसि सर्वासां विभक्तीनाम् अर्थे सः तसि प्रत्ययः उपयुज्यते। अस्तु, तद्विषये विस्तरेण तद्धिते चर्चा भविष्यति। अतः अत्रापि आद्यादित्वात् षष्ठ्यर्थे तसि प्रत्ययः यः विहितः वर्तते सार्वविभक्तिकः, सः यः तसि इति प्रत्ययः विहितः वर्तते सः षष्ठ्यर्थे विहितः वर्तते। तर्हि त्यदादितः इत्यत्र षष्ठ्यर्थः गम्यते, अतः वार्तिकस्य एवम् अर्थः आयाति। आरम्भे पश्यन्तु, अग्रे त्यदादीनाम् इति उच्यते। कथयति त्यदादीनां स्त्रीशेषे अपि। स्त्रीशेषे अपि इति अर्थः कुतः आगतः अचिरेण इव स्पष्टता भविष्यति। त्यदादीनां स्त्रीशेषे अपि सह विवक्षितेषु यः पुमान् यच्च नपुंसकं तद्वशेन लिङ्गप्रतिपादकानि भवन्ति इत्यर्थः। वदामि, इतोपि सरलीकृत्य वार्तिकस्य अर्थं कथयामि। नाम यत्र क्वचित् त्यदादिगणपठितः शब्दः वर्तते, सः स्त्रीलिङ्गे वर्तते, तेन सह अन्यः कश्चन शब्दः पठितः वर्तते, देवदत्तः वा अथवा त्यदादिगणस्थः एव शब्दः, यथा अस्माभिः पूर्वं स च देवदत्तश्च तौ इति पठितम्, अथवा सः च यश्च यौ इति पठितं। तत्र तु एकः पुल्लिङ्गे भवति स्म, परन्तु प्रकृते उच्यते नाम केनचन स्त्रीलिङ्गशब्देन सह, स च शब्दः त्यदादिगणपठितः शब्दः, नाम त्यदादिगणपठितः शब्दः कश्चन यः स्त्रीलिङ्गस्थः, तेन सह यदि कश्चन अन्यः देवदत्तादिशब्दः पठितः भवति पुल्लिङ्गस्थः अथवा नपुंसकलिङ्गस्थः, तदा यदि तस्य स्त्रीलिङ्गस्य एव शब्दस्य, त्यदादिगणपठितस्य स्त्रीलिङ्गस्य एव शब्दस्य यदि एकशेषः जायमानः भवति, तदा तस्मात् यल्लिङ्गम् उत्पद्यते अथवा तस्य यल्लिङ्गं भवति, स्त्रीलिङ्गे विहितः यः शब्दः त्यदादिगणपठितः शब्दः केनचन देवदत्तादिना सह, अवधानेन श्रोतव्यं, तदा तस्य स्त्रीलिङ्गस्थस्य शब्दस्य यल्लिङ्गं भवति तल्लिङ्गं स्त्रीलिङ्गं न भवति, अपि तु तेन स्त्रीलिङ्गेन शब्देन सह अन्यः यः शब्दः पठितः भवति तस्य शब्दस्य यल्लिङ्गं भवति, तदेव लिङ्गं तस्य स्त्रीलिङ्गस्थस्य शब्दस्य अपि भवति। उदाहरणेन इदं स्पष्टीभविष्यति इतोपि। तेन त्यदादिगणपठितशब्देन स्त्रीलिङ्गेन सह अन्यः शब्दः यदि द्वन्द्वादौ पुंलिङ्गस्थः वर्तते, अपि च एकशेषः अस्य प्राप्यमाणः वर्तते, कस्य स्त्रीलिङ्गे विद्यमानस्य त्यदादिगणपठितस्य शब्दस्य, तर्हि तस्य स्त्रीलिङ्गे सतः अपि त्यदादिगणपठितस्य शब्दस्य लिङ्गं तल्लिङ्गं भविष्यति यत् तेन सह अन्यः कश्चन शब्दः पुंलिङ्गस्थः अथवा नपुंसकलिङ्गस्थः पठितः अस्ति इति।
तेन सह अन्यः शब्दः यदि तत्र द्वन्द्वादौ पुल्लिङ्गस्थः वर्तते तर्हि अस्य पुल्लिङ्गत्वं भविष्यति, नपुंसकलिङ्गस्थं यदि वर्तते तर्हि अस्य लिङ्गत्वं भविष्यति इति वार्तिकस्य अर्थः। इदानीं व्याख्यात्रा पुनः यः अर्थः कृतः तं पुनः पश्यन्तु, अवगतं भवति। स्त्रीशेषे इति अर्थः कुतः लब्धः इति चेत् तत्र वार्तिके उक्तं किं पुंनपुंसकतः लिङ्गवचनानि, नाम तेन सह यदि पुंलिङ्गस्थं शब्दं यदि पठितं वर्तते, नाम त्यदादीनां शेषे सति, नाम शेषव्यवस्था यदा क्रियमाणा वर्तते तदा पुल्लिङ्गस्थः यदि शब्दः कश्चन वर्तते अथवा नपुंसकलिङ्गस्थः यदि शब्दः वर्तते तर्हि तस्य यल्लिङ्गं वर्तते तदेव लिङ्गम् अस्य अवशिष्टस्यापि भवति। अतः पुल्लिङ्गस्य नपुंसकलिङ्गस्य तु तत्र परिगणनं कृतं लिङ्गविषये। तर्हि अवशिष्टं किम्? अवशिष्टं स्त्रीलिङ्गमेव। अतः स्त्रीलिङ्गम् अत्र एवं रीत्या युक्त्या अयम् अर्थः लभ्यते। कः अर्थः? स्त्रीशेषे अपि इति। एवं खलु? अतः त्यदादीनां स्त्रीशेषे अपि सह विवक्षितेषु यः पुमान्, नाम सह नाम स्त्रीलिङ्गेन सह तेन सह यः शब्दः कोऽपि अवशिष्टः पुंलिङ्गस्थः यः पुमान् यच्च नपुंसकम् अथवा नपुंसकलिङ्गे अपि कोऽपि वर्तते तद्वशेन लिङ्गप्रतिपादकानि भवन्तीत्यर्थः। नाम तत्कारणद्वारा नाम तद्वशेन नाम तस्य पुल्लिङ्गस्य एव यः सः पठितः वर्तते, सः विवक्षितः वर्तते, तस्य एव लिङ्गम् अथवा नपुंसकस्य एव लिङ्गं लिङ्गप्रतिपादकानि भवन्ति, नाम तस्य एव लिङ्गं प्रतिपादयन्ति इमानि अपि कानि त्यदादीनि, यदा तेषां तत्र स्त्रीशेषः जातः भवति, स्त्रीलिङ्गस्थस्य शब्दस्य शेषः जातः भवति तदा। तर्हि कानि इति नाम प्रतिपादकानि भवन्ति। कानि कथयति अग्रे? कानि इति आकाङ्क्षायाम् अर्थात् त्यदादीन्येव सम्बध्यन्ते, नाम तानि त्यदादीनि इति अर्थः। अतः आकाङ्क्षावशात् अत्र एवं रीत्या वार्तिकस्य अर्थः पूर्यते। समीचीनं। यद्यपि अस्माभिः वार्तिकस्य पदच्छेदादिकं तस्य अर्थः च श्रुतः, पूर्णतया स्पष्टता तु उदाहरणे भविष्यति। उदाहरणं दत्तं किं? सा च देवदत्तश्च इति। सा च देवदत्तश्च किं भवति? तौ इति भवति। तर्हि पश्यन्तु, सा च देवदत्तश्च कथम् अलौकिकविग्रहः? तद् सु देवदत्त सु प्रातिपदिकसंज्ञा सुबुलुक् तद् देवदत्ता इति। तत्र तद् शब्दः स्त्रीलिङ्गे अस्ति इति न विस्मर्तव्यम्, एवं खलु? यतः अलौकिकविग्रहे सा इति रूपेण सः तद् शब्दः श्रूयमाणः वर्तते, अतः एवं खलु? अतः तद् च देवदत्तश्च इत्यत्र त्यदादीनां मिथः सहोक्तौ यत्परं तद् शिष्यते न, अस्य वार्तिकस्य प्रवृत्तिः नास्ति। त्यदादीनि सर्वैर्नित्यम् इत्यस्य सूत्रस्य एव प्रवृत्तिः वर्तते। अतः तद् इति स्त्रीलिङ्गशब्दः अवशिष्यते। समीचीनम्। अतः तस्य केन लिङ्गेन भाव्यम् इति चेत् येन पुंलिङ्गस्थेन शब्देन सह शब्दः तदिति स्त्रीलिङ्गस्थः त्यदादिगणस्थः शब्दः पठितः, तस्य तस्य देवदत्त इति शब्दस्य यल्लिङ्गं तदेव लिङ्गम् अस्यापि भवति। देवदत्त इत्यस्य किं लिङ्गं? तत्र पुंलिङ्गम्। अतः अवशिष्टस्य अत्र स्त्रीलिङ्गस्य तद् इति शब्दस्यापि पुंलिङ्गता एव भवति। अतः तद् शब्दात् द्विवचने औ प्रत्यये सति तौ इति भवति, न तु ते इति। स्त्रीलिङ्गस्य ते इति न भवति द्विवचनान्तं, तौ इत्येव भवति। अतः सा च देवदत्तश्च तौ इत्येव तत्र कथनीयम्। व्याख्यातारमपि पश्यामः किं कथयन् अस्ति। अत्र तच्छब्दः शिष्यते। क्व? सा च देवदत्तश्च तच्छब्दः शिष्यते समभिव्याहृतदेवदत्तशब्दलिङ्गश्च, नाम तेन सह समभिव्याहृतः वर्तते, नाम तेन सह यः पठितः वर्तते अन्यः शब्दः देवदत्तः, तस्य
लिङ्गं किं कथितवान् देवदत्तशब्दलिङ्गश्च शब्दलिङ्गश्च इति कथम् उक्तवान् लिङ्गशब्दस्तु नपुंसकलिङ्गे भवति खलु अतः अत्र तच्छब्दः शिष्यते समभिव्याहृतदेवदत्तशब्दलिङ्गञ्च इति वक्तव्यं वस्तुतः देवदत्त इति शब्दः यः वर्तते तस्य शब्दस्य लिङ्गम् अत्र अवशिष्यते इत्यर्थः एवं खलु देवदत्तशब्दस्तु निवर्तते एव दत्तशब्दस्य तु निवृत्तिः भवत्येव अतः एतेन वार्तिकेन सा व्यवस्था एतादृशी अत्र उच्यते मन्ये इदानीं वार्तिकस्य अर्थः भवतां मनस्सु पूर्णतया स्पष्टतां गतः स्यात् भवतु अन्यदुदाहरणं पश्यन्तु किमुक्तं तच्च देवदत्तश्च यज्ञदत्ता च तानि इति एवं खलु अत्र त्रयाणाम् उक्तिः वर्तते समीचीनम् अतः तद् च अलौकिकविग्रहः कथं भविष्यति तद् सु देवदत्त सु यज्ञदत्ता सु एकशेषः केन त्यदादीनि सर्वैर्नित्यम् इत्यनेन एकशेषः क्रियते अतः एकशेषे सति त्यदादिगणपठितः शब्दः अवशिष्यते तद् इति खलु अत्र तद् इति शब्दः यः वर्तते वस्तुतः तद् च इति अतः नपुंसकलिङ्गे एव अस्ति न वा नाम नपुंसकलिङ्गस्यापि अत्र अन्तर्भावः अस्ति परन्तु अत्र गतवार्तिकेन पठितः यः नियमः वर्तते सः प्रवर्तते वा न वा इति द्रष्टव्यम् अस्ति इदानीम् अग्रे व्याख्यातारं पश्यन्तु किं कथयति पुन्नपुंसकयोरिति नाम मूले किमुक्तं पुन्नपुंसकयोस्तु परत्वान्नपुंसकं शिष्यते इति अत्र तच्च देवदत्तश्च यज्ञदत्ता च इदानीम् अत्र तद् इति शब्दः नपुंसकलिङ्गे वर्तते देवदत्तशब्दः इति स्त्रीलिङ्गे तत्र देवदत्तशब्दः इति पुल्लिङ्गे वर्तते यज्ञदत्ता इति शब्दः स्त्रीलिङ्गे वर्तते एवं खलु तर्हि एकशेषः कस्य तद् इत्यस्य यद्यपि सः नपुंसकलिङ्गे एव वर्तते परन्तु अवशिष्टस्तु तद् इत्येव खलु अतः तत्र परत्वात् नपुंसकलिङ्गत्वस्य एव प्रवृत्तिः भवति यद्यपि स्त्रीलिङ्गे नास्ति इदं नपुंसकलिङ्गे अस्ति इत्यपि स्मरन्तु अतः परत्वात् नाम परत्वा नाम किं तत् पश्यन्तु किं कथयन् अस्ति पुन्नपुंसकतः लिङ्गवचनानि इत्यत्र पुमपेक्षया नाम पुंसः अपेक्षया नपुंसकस्य पाठतः परत्वावगमनादित्यर्थः वार्तिके पश्यन्तु त्यदादितः शेषे पुन्नपुंसकतः तत्र पुं शब्दः पूर्वं पठितः वर्तते नपुंसक इति शब्दः परतः पठितः वर्तते अतः प्रकृते देवदत्त इति शब्दस्य पुंलिङ्गत्वं भविष्यति वा कस्य तच्छब्दस्य अथवा तत्र यज्ञदत्ता इति यत् स्त्रीलिङ्गं वर्तते अस्य यल्लिङ्गं वर्तते स्त्रीलिङ्गं तत् स्त्रीलिङ्गं भविष्यति वा कस्य तच्छब्दस्य स्त्रीलिङ्गं तु सूत्रान्न भवितुमर्हति कुतः वार्तिके स्त्रीलिङ्गस्य तु परिगणनमेव न कृतं वर्तते पुन्नपुंसकतः इत्युक्तं तद् इत्यस्य लिङ्गं वर्तते नपुंसकलिङ्गं देवदत्त इत्यस्य लिङ्गं वर्तते पुंलिङ्गं तर्हि केन लिङ्गेन भाव्यं तत् शब्दः यः अवशिष्टः वर्तते एकशेषद्वारा तत्र कस्य लिङ्गेन भाव्यं
चेत् तत्र वार्तिके यस्य परत्वं वर्तते, वार्तिके पुम् इति पूर्वं पठितं, नपुंसक इति शब्दः परतः पठितः, अतः परतः एव अत्र बलीयस्त्वात् तस्य एव प्रकृते लिङ्गं भवति, अतः तानि इत्युच्यते। सा च देवदत्तश्च इत्यत्र तु गत उदाहरणे नपुंसकलिङ्गस्य शब्दस्य निवेशः एव नास्ति, तस्य उक्तिः एव नास्ति, अतः तत्र तु अस्य प्रवृत्तिः न भवति। तत्र तु नपुंसकलिङ्गस्य प्रसङ्गः एव नास्ति, नाम तत्र परत्वमेव परत्वस्य नाम नपुंसक इत्यत्र परत्वस्य एव बलीयस्तु प्रसङ्गः एव नास्ति, बलीयस्तु प्रसङ्गस्तु प्रकृते वर्तते, तच्च देवदत्तश्च यज्ञदत्ता च इत्यत्र वर्तते। अतः एवं रीत्या व्यवस्था ज्ञातव्या। अपि च इदम् आवश्यकं नास्ति यत् सर्वत्रापि तत्र नाम स्त्री इति शब्दः मध्ये भवेदेव इति तु अपेक्षितम् इति आवश्यकं नास्ति खलु इत्यस्ति। क्वचित् उदाहरणेषु तत्र स्त्रीलिङ्गस्थः शब्दः न स्यादपि, यथा अत्र दत्तमेव उदाहरणं, किं तच्च देवदत्तश्च यज्ञदत्ता च इति इत्यस्ति। तर्हि प्रकृते तच्छब्दः स्त्रीलिङ्गे न प्रयुक्तः, नपुंसकलिङ्गे प्रयुक्तः, अतः तच्छब्दस्य त्यदादिगणपठितत्वात् तस्यैव अवशेषः भविष्यति खलु। स्त्रीलिङ्गे च यः शब्दः प्रकृते वर्तते यज्ञदत्ता, सः शब्दस्तु त्यदादिगणे न पठितः, एवं किल। अतः तस्य तु शेषः भवितुं नार्हति। त्यदादीनि सर्वैर्नित्यं, सर्वैः सह नित्यतया त्यदादीनि एव शिष्यन्ते, अतः नपुंसकलिङ्गे विद्यमानं तच्छब्दस्वरूपमेव अत्र अवशिष्यते। तस्य लिङ्गनिर्णये अत्र विचिकित्सा। अतः तत्र परत्वात् नाम वार्तिके परत्वात् नपुंसकलिङ्गस्य एव प्रवृत्तिः भवति, पुंलिङ्गस्य प्रवृत्तिः न भवति, अतः तानि इत्येव उच्यते इति एतावान् विशेषः अस्मिन् वार्तिके वर्तते। इदानीम् अग्रे तत्र एतस्य वार्तिकस्य कश्चन निषेधः उच्यमानः वर्तते। अवधानेन सह निषेधः अस्माभिः श्रोतव्यः, पठनीयः। तदेवं वर्तते, वार्तिकम् अग्रिमम् एवं वर्तते, किम् अद्वन्द्वतत्पुरुषविशेषणानामिति वक्तव्यम् इति। वार्तिकस्य पदच्छेदं पश्यामः। अद्वन्द्वतत्पुरुषविशेषणानाम् इति षष्ठीविभक्तेः बहुवचनान्तं पदं भवति। इति अव्ययपदं भवति। वक्तव्यमिति नपुंसकलिङ्गे भवति प्रथमान्तं। विग्रहः द्रष्टव्यः वार्तिकस्य प्रथमस्य पदस्य। द्वन्द्वश्च तत्पुरुषश्च, द्वन्द्वतत्पुरुषौ, तयोः विशेषणानि द्वन्द्वतत्पुरुषविशेषणानि, एवं खलु। न द्वन्द्वतत्पुरुषविशेषणानि अद्वन्द्वतत्पुरुषविशेषणानि, तेषाम् अद्वन्द्वतत्पुरुषविशेषणानाम् इति प्रथमाविभक्तेः षष्ठीविभक्तेः बहुवचनं भवति। अर्थं पश्यामः, पश्यन्तु व्याख्यातारं। द्वन्द्वतत्पुरुषविशेषणानां त्यदादिनां स्त्रीशेषे त्यदादितः शेषे पुन्नपुंसकतः लिङ्गवचनानि इत्येतन्न भवति इत्यर्थः। नाम पूर्वं यद् वार्तिकं पठितं तस्य वार्तिकस्य निषेधवार्तिकम् इदं वर्तते। तेन यद् कार्यं क्रियते तद्
केषुचित् क्षेत्रेषु नापेक्षितम् अतः तस्य प्रतिषेधः क्रियते समीचीनं पुनः वार्तिकस्य अर्थः सकृद आलोचनीयः पठनीयः किं कथयति द्वन्द्वतत्पुरुषविशेषणानां नाम द्वन्द्वस्य विशेषणं यद् वर्तते तत्पुरुषस्य विशेषणं भवते यद् वर्तते तद् किं विशेषणं कीदृशं विशेषणं भवति इति अस्माभिः पूर्वम् असकृत् पठितम् अस्ति द्वन्द्वसमासे तत्पुरुषसमासे च इह अपि पठिष्यते द्वन्द्वतत्पुरुषविशेषणानां त्यदादीनां स्त्रीशेषे नाम केषां त्यदादीनां स्त्रीशेषः यदा भवति तदा तस्यां स्थितौ यदा स्त्रीत्वस्य शेषः भवति तदा त्यदादितशेषे पुंनपुंसकतोलिङ्गवचनानि इति यद्वार्तिकम् अधुनैव पठितम् इत्येतन्न भवति तस्य वार्तिकस्य तत्र प्रवृत्तिः न भवति अतः गतवार्तिकं यद् अस्ति तद्वार्तिकं सम्यक् बुद्धौ यदि अस्ति तदा एव अस्य वार्तिकस्यापि अर्थस्फुटता भवति अस्तु वार्तिकस्य पदच्छेदः वार्तिकार्थश्च अस्माभिः अद्य दृष्टः तत्र उदाहरणे सन्त्यत्र विचाराः सूक्ष्माः तान् विचारान् वयं श्वः द्रक्ष्यामः अद्य तावत् अत्रैव मङ्गलं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः एवञ्च अस्माकम् एकशेषप्रकरणस्य चतुर्थः अयं पाठः समाप्तिं गतः।